जब आप हनुमान जी की पूजा करते हैं तो हनुमान जी की जब प्रदक्षिणा होती है तो तब यह मंत्र पढ़े। स्वयं ब्रह्मा स्वयं विष्णु साक्षात् देवो महेश्वरः सूर्यमण्डलकः श्रीदः पातु कालत्रपेऽपि माम्। स्वयं ब्रह्मा स्वयं विष्णुः साक्षात् देवो महेश्वरः सूर्यमण्डलकः श्रीदः पातु कालत्रपेऽपि माम्। स्वयं ब्रह्मा स्वयं विष्णुः साक्षात् देवो महेश्वरः सूर्यमण्डलकः श्रीदः पातु कालत्रपेऽपि माम्।